chapter 9, sloka 33. किं पुनर्ब्राह्मणा पुण्याः किं पुनर्ब्राह्मणा पुण्याः किं पुनर्ब्राह्मणा पुण्याः भक्ता राजस्य यस्तथा भक्ता राजस्य यस्तथा भक्ता राजस्य यस्तथा किं पुनर्ब्राह्मणा पुण्याः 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 भक्ता राजस्य यस्तथा अनित्यमसुखं लोकम् अनित्यमसुखं लोकम् अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् इमं प्राप्य भजस्व माम् इमं प्राप्य भजस्व माम् अनित्यमसुखं लोकम् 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 इमं प्राप्य भजस्व माम् किं पुनर्ब्राह्मणा पुण्याः भक्ता राजस्य यस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.